బంధువులారా, ఈరోజు అథర్వవేద పారాయణంలో 8వ రోజు సాయంకాలము. ఈరోజు 1912వ మంత్రం నుండి మనం ఆహుతులు ఇస్తున్నాము. అందరూ స్వాహాకారం చెప్పండి. ఓం సమితో అగ్నిర్వృషణారథి దివస్తప్తో ఘర్మో దుహ్యతే వామిషేమధు వయం హివాం పురుదమాసో అశ్వినా హవామహే సదమాధేషు గారవః. ఓం సమితో అగ్నిరశ్వినా తప్తం వాం కర్మ ఆగతం దుహ్యంతే నూనం వృషణే హరేణ వోదస్ర మదంతి వేదసః. స్వాహా స్వాహా కృతః శుచిర్దేవేషు యజ్ఞేయో అశ్వినోషమసో దేవపాణః తము విశ్వే అమృతాసో జుషాణా గంధర్వస్య ప్రత్యాస్నా విహంతి. ఓం యదుశ్రియా స్వాహుతం ఘృతం అయోయం సవామశ్వినా భాగాగతం మాధ్వీధత్తారా విదధస్య సత్పదీ తప్తం ఘర్మం పిబతం రోచనే దివః. ఓం తప్తో మాం ఘర్మో నక్షతు స్వహోతా స్వామధ్వర్యుశ్చరతు వయస్వాం మధోర్దుగ్ధస్యాశ్వినా తనాయా వీతం పాతం వయస ఉశ్రియాయాః. ఓం ఉపద్రవ పయసా గోధుఘోషమాఘరే సించ పయ ఉశ్రియాయాః వినాకమఖ్యత్ సవితా వరణ్యోను ప్రయాణముషసో విరాజతి. ఓం ఉపహ్వయే సుదుఘాధేను వేదాం సుహస్తో గోధుగురదోహయేనాం శ్రేషం సవం సవితా సా విషన్నో విద్ధో కర్మస్తదుషు ప్రవోచ. ఓం హ్రీం గృణ్వతి వసుపత్ని వసూనాం వత్సమిచ్ఛన్తి మనసా న్యాగన్ దుహామశ్విభ్యాం పయో అగ్నేయం సావర్ధతాం మాతే సౌభగాయ. ఓం దుష్టో నమో నారిధిర్దురోణ ఇమం నో యజ్ఞముపయాహి విద్వాన్ విశ్వా అగ్నే అభియుజో విహత్య శత్రూయతామాభరా భోజనాని. ఓం అగ్నే శర్ధమాతే సౌభగాయ తవ ద్యుమ్నాన్యుత్తమాని సంతో సంజాస్పత్యం సుయమమాకృణుష్వ శత్రూయతామభితిష్ఠామహాంసి. ఓం సూయవసా భగవతీ భూయా అధా వయం భగవంతః స్యామ అద్ధితృణమగ్నే విశ్వధాణీం ఇవ శుద్ధముదకమాచరంతి. ఓం అపచితాం లోహినీనాం కృష్ణామాదేతి శుశ్రుమ మునే దేవస్య మూలేన సర్వా విద్యామితాహం. స్వాహా ఓం విద్యామ్యాసాం ప్రథమాం విద్యామ్యుతస్తుకామివ ఇదం జగాన్యామాసామాచ్చినద్భిస్తుకామివ. ఓం వాసేనాహం వదసా వితయీర్ష్యామమీవదం అధో యో మనుష్యే పదేతముతే శమయామసి. స్వాహా ఓం వ్రతేన త్వం వ్రతపతే సమక్తో విశ్వాహా సుమనాదీదిః తావయం సాదవేద సమిద్ధం ప్రజావంత ఉపసదేవ సర్వే. స్వాహా ఓం ప్రజావతీః సూయవసే రుషంతీః శుద్ధా అపశుక్రపాణే పిబంతి మావస్తేన ఈశతామహశంసా పరివో రుద్రస్య హేతిర్వృణక్తో. స్వాహా ఓం పదజ్ఞాతారమతయా సంహితా విశ్వనామీ ఉపమా దేవే దేవే విరేతా.
इमं गोष्ठमिदं सदो भृतेन अस्मासमुक्षत ॐ आसुस्रसो असतीभ्यो असत्तराः सेहोरसदानवयादिकेदीयसी स्वाहा या ग्रैरापचितो या उपपक्ष्याः बीजाम्यापचिता स्वयं स्रसः ॐ यकीकसाः प्रशृणाति तलीद्यमवतिष्ठति निर्भासं सर्वं जायान्यं यः कश्यपकुलीश्रितः स्वाहा पक्षी जायान्यः पतति सा विशति पौरुषं तदक्षितस्य भेषजमुपयोः सुक्षतस्य च स्वाहा ॐ विद्मवैते जायान्यजानं यतो जायान्यजायसे कथं हतक्रत्वं मनो यस्य कृण्मो हविगृहे ॐ दृशद्विव कलशे सोममिन्द्रपुत्रः शूरसमरे वसूनां माध्यन्दिने सवन आवृषस्वरैष्ठानो रयिमस्मासु देहि ॐ सान्तपना इदं हविर्मुदस्तजुजुष्टन अस्माकोदीरिषादसः ॐ यो नो मर्तो मरुतो दुर्पणायस्यश्चित्तानि वपसो जिघांसति द्रुहापाशान् प्रतिमुञ्चतां सस्तपिष्टेन तपसा अन्तनान्तं स्वाहा ॐ संवत्सरीणामरुता स्वर्गा उरुक्षयाः सगनामानुशासा ते अस्मत्पाशान् प्रमुञ्चत्वेन सह सान्तपनामत्सरमारयिष्णवः ॐ विदे मुञ्चामि रशनामि योक्त्रं विनियोजनम् इहैव त्वमजस्रयेभ्यग्ने स्वाहा अस्मै क्षत्राणि धारयन्तमग्ने युनज्मित्वा ब्रह्मणा दैव्येन दीदीयस्मभ्यं द्रविणेह भद्रं प्रेमं वोचो हविर्तां देवतासु ॐ यत्ते देवाः कृण्वन् पागधेयममावास्ये संवसन्तो महित्वा तेनानो यज्ञं विप्रुहि विश्ववारे रयिं नो देहि सुभगे सुवीरम् ॐ आहमेवाश्रमावास्या मामा वसन्ति सुकृतो मयि मे मयि देवा उभये साध्याश्चेन्द्रज्येष्ठाः समगच्छन्त सर्वे स्वाहा ॐ आगन् रात्रे सङ्गमणि वसूनामूर्जं पुष्टं वस्वावेशयन्ति अमावास्यायै हविषा विधेमोर्जं दुहाना पयसा नागन् स्वाहा ॐ अमावास्येन त्वदेतान्यन्यो विश्वारूपाणि परिभोजजान यत्कामासे लूमस्तन्नो अस्तु वयं स्याम पतयो रयीणां स्वाहा ॐ पूर्णा पश्चादुत पूर्णा पुरस्तादुन्मध्यतः पूर्णमासीदिगाय तस्यां देवैः संवसन्तो महित्वा नागस्य पृष्ठे समिषामधेम ॐ वृषभं वाजिनं वयं पौर्णमासं यजामहे तनो रदात्वक्षितां रयिमनुपरस्वतीम् ॐ प्रजापतेन त्वदेतान्यन्यो विश्वारूपाणि परिभोजजान यत्कामास्ते गोमस्तन्नो अस्तु वयं स्याम पतयो रयीणां स्वाहा ॐ पौर्णमासी प्रथमायज्ञयासी रत्नां रात्रीनामति सर्वरेषु ये त्वां यज्ञैर्यज्ञे अध्रयन्त्यमीते नाके सुकृता प्रविष्टाः स्वाहा ॐ पूर्वापरं चरतो माययैतो शिशु क्रीडन्तो परियातोर्नवं विश्वान्
नान्यो भुवना विचष्टरूपं रज्ञो विदधायसे नवः ॐ नवो नवो भवसि जायमानो नाकेतुरुषसामि शक्रम् भागं देवेभ्यो विदधास्यामि प्रचन्द्रमस्ति रसे दीर्घमायुः ॐ सोमस्यांशो युगां पते नूनो नामवासि अनूनं दर्शमाकृति प्रजया च धनेन च ॐ दर्शोऽसि दर्शतोऽसि समग्रोऽसि समन्तः समग्रः समन्तो भूयासां गोभिरश्वैः प्रजया पशुभिर्गृहैर्धनेन स्वाहा योऽस्मावेष्टियं वयं विश्वस्तस्य त्वं प्राणेनाप्यायस्व आवयं याशिषीमहि गोभिरश्वैः प्रजया पशुभिर्गृहैर्धनेन ॐ यं देवांशुमाप्यायन्ति यमक्षिता भक्षयन्ति तेनास्मादिन्द्रो वरुणो बृहस्पतिराप्यायन्तु भुवनस्य गोपाः ॐ अभ्यच्यता सुष्ठितिं गव्यमादिमस्मासु भद्रा द्रविणानि दत्ता इमं यज्ञं नयत देवकानो घृतस्य धारा मधुमत्पवन्ताम् ॐ मय्यग्रे अग्निं गृह्णामि साक्षेत्रेण वर्चसा बलेन मयि प्रजां मय्यायुर्दधामि स्वाहा मय्यग्निम् ॐ इहैवाग्ने अधिधारया रयिं मात्वानि क्रन्पूर्वचित्तानि कारिणः शैत्रेणाग्ने सुयममस्तु तुभ्यमुपसर्ता वर्धतां ते अनिश्रुतः स्वाहा ॐ अन्वग्निरुषसामग्रमध्यरन्वहानि प्रथमो जातवेदाः अनुसूय उषसो अनुरश्मीननुजावा पृथिवी आविवेश ॐ प्रत्यग्निरुषसामग्रमख्यप्रत्यहानि प्रथमो जातवेदाः प्रतिसूर्यस्य पुरुधा च रश्मिन्वरिजावा पृथिवी आततान ॐ घृतं ते अग्ने दिव्ये सदस्ते घृतेन त्वामनुरज्या समिद्धे घृतं ते देवीर्न्यप्य आवहन्तु घृतं तुभ्यं दुहतां गावो अग्ने स्वाहा ॐ अप्सुते राजन्वरुण गृहो हिरण्ययोमितः ततो धृतव्रतो राजा सर्वा धामानि मुञ्चतु वरुणेति यदोचिमपतो वरुणमुञ्चनः ॐ उदुत्तमं वरुणपाशमस्वदवाधमं विमध्यमं श्रद्धाय अधावयमादित्यगते तवानागस्वनितरे श्याम स्वाहा ॐ रासत्पाशां वरुणमुञ्च सर्वाण्य उत्तमाधमा वारुणानि दुष्वर्णं दुरितं विश्वास्मदत गच्छेम सुकृतस्य लोकम् स्वाहा ॐ अनादृश्यो जातवेदामर्त्यो विराडग्ने क्षत्रभृद्दीदिह विश्व अमीवाः प्रमुञ्चन्मानुषीभिः शिवाभिरज्य परिपालिनो गयं स्वाहा क्षत्रमभिवामभोजो जायता वृषभदर्शनीनाम् अपानुदो जनमभित्रायन्तमुरुं देवेभ्यो अकृणोरुलोकम् स्वाहा ॐ मृगो न भीमा कचरो गिरिष्टाः परावता जगम्यात्परस्याः सृगं शंसाय पविन्द्रदिग्मं विशत्रोन्ताडिविमृतो नुदस्व ॐ शुभाजिनं देवदूतं सहोवानं तरुतारं रथानाम् अरिष्टनेमिं पृतनादिमाशुं स्वस्तये ताक्ष्यमिहाहुवेम ॐ त्रातारमिन्द्रमवितारमिन्द्रं
हवे हवे सुहवं शूरमिन्द्रम् पुरेनुशक्रं पुरोहतमिन्द्रं स्वस्ति न इन्द्रो मघवान् कृणोतु स्वाहा यो अग्नो रुद्रो यो अप्स्वन्तर्यवोषधीर्विरुदहाविवेश य इमा विश्वा भुवनानि चाप्लुटे तस्मै रुद्राय नमो अस्त्वग्नये ॐ अभिशरीरस्य ऋण्वासि विषे विषमपृक्था विषमित्वा पृक्थाः अहिमेवाभ्यसेहितं यहि स्वाहा ॐ अपोदिव्याचायिषं रसेन समपृक्ष्महि अयस्वानग्नागमं तं मां संसृजवर्चसा स्वाहा वर्चसा सुजसम्प्रजया समायुषा विद्युर्मे अस्य देवा इन्द्रो विद्यासा ऋषिभिः स्वाहा इदमापः प्रवहतावद्यं चमलं च यच्चाभिरुद्रोहं मृतं यच्च शेपे अभिरुणं स्वाहा ॐ येदोऽस्येदिशीय समिदसि समेदिशीय तेजोऽसि तेजोमयि देहि स्वाहा ॐ अभिवृच्छ पुराणभद्रतरेरिव पुष्पितं वोदोदासस्य दम्भय स्वाहा ॐ वयं तदस्य संवृतं वस्येन्द्रेण विभजामहे माम्लापयामि भज शिप्रं वरुणस्य व्रतेन ते स्वाहा ॐ यदा शेपो अपायातै श्रीशुषाधनामयाः अवस्तस्य क्रदीवता शाङ्कुलस्य नितोदिनः यदा ततमवदत्तनुययुक्तं न दत्तनु स्वाहा ॐ इन्द्रसूत्रामा स्ववाम् अवोभिः सुमृढीको भवतु विश्ववेदाः वादतां वेषो अभयं न कृणोतु सुवीर्यस्य पतयः स्याम स्वाहा ॐ सा सुत्रामा स्ववा इन्द्रो अस्मदाचिद्वेष समुदर्युयोतो तस्य वयं सुमतो यज्ञिरस्यापि भद्रे सौमनसे स्याम स्वाहा ॐ इन्द्रेण मन्युना वयमभिश्यामः प्रण्यतः घ्रन्तो घृत्वाण्यप्रदीः स्वाहा ॐ ध्रुवं ध्रुवेण हविषाव सोमं नयामसि यथा न इन्द्र एव लीशिषा सम्मनसस्करन् स्वाहा ॐ उदस्य श्यामौ विधुरौ गृद्धौ जामिव पेततुः उच्चोचन प्रशोचनावस्योच्छोचनो हृदः स्वाहा ॐ अहमेनावुरतिष्ठतं गावो श्रान्तसदाविव कुर्कुराविव कूजन्तावुदवन्तो मृगाविव स्वाहा ॐ आतो दिनौ नितो दिनावधो सन्तो दिनावुका अभिनाह्यां यस्य नेत्रं ध्यायिता श्रीपुमान्यभार ॐ असदङ्गावा सदनेयपरपसतिं वयः आस्थाने पर्वतास्तु स्थाम्निवृक्कावतिष्ठिपं स्वाहा ॐ यदत्यत्वा प्रयति यज्ञे अस्मिन् होतश्चिकित्वन्न वृणीमहीहः ध्रुवायो ध्रुवमुदाशिरिष्टिरविद्वान् यज्ञमुपयाहि सोमं स्वाहा ॐ समिन्दनो मनसानेश गोभिः संसूरिभिर्हरिवंशं स्वस्त्या सम्ब्रह्मणा देवहितं यदस्ति संदेवानां सुमतो यज्ञियानां स्वाहा ॐ यानावहौषते देवदेवासान् प्रेरयसे अग्ने सदस्ते यक्षिवांसा पपिवांसो मधुन्यस्मै दत्तवसवो वसूनि स्वाहा ॐ सुगावो देवाः सदना कर्मया आदित्मसवने माजुषाणाः भरमाणा भरमाणा स्वावसूनि वसुं कर्मदिवमारोहतानो स्वाहा
यज्ञपतिं गच्छ स्वाम्योनि गच्छ स्वाहा ये सते यज्ञो यज्ञपते सा सुकवाकः सुवीर्यः स्वाहा वषड्भुतेभ्यो वशुर्भूतेभ्यः देवा गातुमिदो गातुं विद्वा गातुमिता स्वाहा मनसस्पत इमं नो देवेषु यज्ञं स्वाहा दिवि स्वाहा पृथिव्यां वाहान्तरिक्षे स्वाहा वाते धाम स्वाहा संबर्हि रक्तं महिषा घृतेन समिन्द्रेण वसुना संमरुद्भिः तं देवैर्विश्वदेवेभिरक्तमिन्द्रं गच्छतु हविः स्वाहा हरिस्तृणीः परिदेहि वेदिं माजामिं मोषीयमयाशयानां होतु शतनं हरितं हिरण्ययं निष्कायेते यजमानस्य लोके ॐ पर्यावर्ते दुष्स्वप्न्या पापात् स्वप्न्यादभूत्याः ब्रह्ममन्तरं कृण्वे परा स्वप्नमुखाः शुचः ॐ यत्स्वप्ने अन्नमश्नामि न प्रातरधिगम्यते सर्वं तदस्तु मे शिवं नैतद्दृश्यते दिवा नमस्कृत्य जावा पृथिवीभ्यामन्तरिक्षाय मृत्यवे मेक्षाम्याधुस्तुष्टन्मामाहिंसि शूरीश्वराः स्वाहा को अस्यानो दुहो वद्यवत्या उन्नेष्यति क्षत्रियो वस्य इच्छन् को यज्जनामः कः गोपुरेणामः को देवेषु वसु मनुते दीर्घमायुः स्वाहा कः वृष्णिं धेनुं वरुणेन दत्तामथर्वणेषु दुगां नित्यवत्सां बृहस्पतिना सख्यं जुषानो यथा वशं तन्वः कल्पयाति स्वाहा अप्रकामं पौरुषेयात्मनो धैर्यं यचः प्रणीतिरभ्या वर्तस्व विश्वेभिः सखिभिः सह स्वाहा यदस्मृति चक्रुमा किञ्चिदग्न उपारिमचरणे जातवेदः तदा पाहि त्वं न प्रचेत शुभे सखिभ्यो अमृतत्वमस्तु नः स्वाहा अवदिवस्तारयन्ति सप्त सूर्यस्य रश्मयः आवा समुद्रिया धारा सास्ते शल्यमसि स्रसन् स्वाहा यो वस्तायद्दीप्सति यो नः विश्वो विद्वानरणो वानो अग्ने प्रतीच्येतरणी दत्पतीरान्मैषामग्ने वास्तु भूमो अपद्यं स्वाहा यो न सुप्तां जाग्रतो वाभिदासातिष्ठतो वाचरतो जातवेदः वैश्वानरेण सयुजा सजोषास्तां प्रतीचो निर्तः जातवेदः स्वाहा इदमुग्राय बभ्रवे नमो यो अक्षेषु तनूवसि घृतेन कलिं शिक्षामि स नो मृडाति वृषे स्वाहा घृतमप्सराभ्यो वः त्वमग्ने पांसु नक्षेभ्यसि गता अपश्च यदा भागं हव्यदातिं जुषाणा मदन्ति देवा उभयानि हव्या स्वाहा अप्सरसा सतमादं मदन्ति हविर्दानमन्तरासु यज कामे हस्तो संसृजन्तु घृतेन सपत्नं मे कितवं रन्धयन्तु ॐ आदिरावं प्रतीधीम्ने घृतेनास्माभिक्षर वृक्षमिवाशन्यादयो अस्मान् प्रतिधीयति स्वाहा यो नो द्युवेदनमिदं चकार यो अक्षाणां ग्रहणं शोषणं च स नो देवो हविरिदं जुषाणो गन्धर्वेभिः सदमादं मधेम संवसवैति वो नामधेयमुग्रं पश्याराशभृतो यक्षाः तेभ्यो वैन्दवो
हविषा धेनु वयं स्याम पदयोरयीनां स्वाहा ॐ देवानयनादितो हुवे ब्रह्मचर्यं यदुषिम आश्यां यद्बभ्रो न लभेतेनो गुणन्वीकृषे स्वाहा आग्ने इन्द्रस्य दाशुषे हतो वृत्राण्यप्रति उवाहि वृत्रहन्तमा स्वाहा याप्यामलयं स्वरग्न एव ततस्तुर्भुवनानि विश्वा रजर्षणी वृषणा वज्रबाहो अग्निमिन्द्रं वृत्रहणा हुवेहम् ॐ उपत्वा देवो अग्रगजमसेन बृहस्पतिः इन्द्रगीर्भिर्ना विषयजमानाय सुन्वते स्वाहा इन्द्रस्य गोक्षिरसि सोमधान आत्मा देवानामुतमानुषाणाम् इह प्रजाजनयास आसुया अन्यत्रे हतास्ते रमन्ताम् ॐ शुम्भणी जावा पृथिवी अन्ति सुम्ने महिव्रते आपा सप्त शुश्रुवृद्धेवी स्थानो मुञ्चन्त्वं हसः स्वाहा मुञ्चन्तु माशपत्या रतो वरुण्यादुत अतो यमस्य पट्वीषाद्विश्वस्मादेव किल्विषात् स्वाहा तृष्टिके तृष्टवन्दन उदमों चिन्ति तृष्टिके यदा पृथद्विष्टासो मुष्मै शेप्यावते ॐ दृष्टासि दृष्टिका विषा विषादज्ञासि परिवृत्ता यथास्य शवस्य वशेव स्वाहा क्षणाभ्यादेहं हृदयादधे आदे मुखस्य सङ्कासा सर्वं देवच्छादधे स्वाहा प्रेतो यन्तु याद्याः प्राणुद्याः प्रोऽशस्तयः अग्निरक्षस्व निरन्तु सोमो हन्तु दुरस्य धीः स्वाहा लक्ष्मीनश्येता प्रामुदा पदा अयस्मयेनाङ्केन विशते त्वा सजामसि स्वाहा यामालक्ष्मीः पतयालोरजुष्टाभिजस्कन्दवन्दनेन वृक्षम् अन्यत्तास्मत्सवितस्तामितो हिरण्यहस्तो वसुनो हराणः स्वाहा लक्ष्म्यो मर्त्यस्य साकं तन्वाजुनिषोधिजाताः तासां वाविष्टानिरितः प्रहिम्नः शिवास्मभ्यं जातवेदो नियच्छ स्वाहा ॐ एतायेनाव्याकरं खिलेगाविष्ठिता इव रमन्तां पुण्या लक्ष्मीयाः पापिस्तानीनशम् ॐ नमो रूराय क्षवनाय नोदनाय धृष्णवे नमः शीताय पूर्वकामकृत्वने स्वाहा यो हन्ये दुर्वयद्दुरभ्येतीमं मण्डोकमभ्येत्वतः स्वाहा आमन्त्रैरिन्द्रहरिभिर्याहि मयूररोमभिः मात्वा केचिद्वियमन्विं न पाशिनोति धन्वेव ताङ्गिः स्वाहा ॐ मर्माणि ते वर्मणा धारयामि सोमस्त्वा राजामृतेनानुवस्ताम् पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मरन्तु मह्यं दत्त्वा व्रजत ब्रह्मलोकं स्वाहा इदं गायत्र्यै धन्नमः।